उभयतः सप्तेन्द्रियाणि उभयतः सप्तेन्द्रियाणि जल्पितं त्वेपदिह्यते जल्पितं त्वेपदिह्यते शुक्लकृष्णे संवत्सरस्य शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति तस्यैषा भवति शुक्रन्ते अन्यद्यजतन्ते अन्यत् शुक्रन्ते अन्यद्यजतन्ते अन्यत् विषुरूपे अहनीद्योरिवासि विषुरूपे अहनीद्योरिवासि विश्वाहि माया अवसि स्वधावः विश्वाय माया अवसि स्वधावः भद्राते पोषन्निहरातिरस्त्विति भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनम् नात्र भुवनम् न पूषा न पूषा न पशवः न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् योऽस्य महानर्थ उत्पत्स्यमानो भवति योऽस्य महानर्थ उत्पत्स्यमानो भवति इदम् पुण्यम् कुरुष्वेति इदम् पुण्यम् कुरुष्वेति तमाहरणम् दद्यात् तमाहरणम्